राक्षसस्य रोगः। रघुनन्दनः कश्चन वैद्यः। तस्य गृहं यस्मिन् ग्रामे आसीत् ततः अनतिदूरे एकं घोरम् अरण्यम् आसीत्। तस्य औषधानि रामबाणायन्ते स्म। अतः तस्य गृहं सर्वदा चिकित्सापेक्षिभिः पूर्णं भवति स्म। रघुनन्दनः रोगिभ्यः शुल्कं न स्वीकरोति स्म। तथापि रोगोपशमनं प्राप्तवन्तः बहवः स्वशक्त्यानुसारं धनधान्यादिकं समर्पयन्ति स्म। एतेन एव तदीयं जीवनं प्रचलति स्म। तस्य पत्न्यै भानुमत्यै एषः व्यवहारः सर्वथा न रोचते स्म। वैद्यः प्रभूतं धनं सम्पादयति, अतः मम पतिगृहं सम्पद्भरितम् एव भविष्यति। पतिगृहे स्वर्णाभरणानि बहूनि भविष्यन्ति। कौशेयशाटिकाः एव प्रतिदिनं धरेयम् इति तस्याः स्वप्नः आसीत्। किन्तु अत्र भोजनद्वयस्य अपि अभावः। एकदा मध्यरात्रसमये द्वारताडनशब्दः श्रुतः। रघुनन्दनस्य तत्पत्न्याः च जागरणं जातम्। एतस्मिन् गृहे रात्रौ निश्चिन्ततया निद्रां कर्तुम् अपि अवकाशः नास्ति। हा हन्त! अत्र आगच्छतां रोगिणां समयासमयविवेकः एव सर्वथा नास्ति इति स्वगतं वदन्ती भानुमती उत्थाय गत्वा द्वारम् उद्घाटितवती। वैद्यः ताम् अनुसृत्य गतवान्। द्वारम् उद्घाटितवती भानुमती भीत्या चीत्कुर्वती अन्तः आगतवती। यतः द्वारस्य पुरतः कश्चन घोरराक्षसः स्थितः आसीत्। अलं भीत्या समीपस्थे अरण्ये निवसन् राक्षसः अहम्। चिकित्सार्थं मया आगतम्। केभ्यश्चित् दिनेभ्यः महती श्रान्तिः मां बाधते। भवतः नाम श्रुत्वा अहम् अत्र आगतः इति रघुनन्दनम् उक्त्वा हस्ताभ्यां शिरः गृहीत्वा उपविष्टवान् राक्षसः। अस्मान् खादितुम् अयं न आगतः, प्रत्युत चिकित्सार्थम् आगतः इति चिन्तयतोः तयोः दम्पत्योः भीतिः अपगता। किं कष्टं भवतः इति अपृच्छत् रघुनन्दनः। राक्षसः दीर्घं निःश्वस्य अवदत्, सर्वदा पिपासा बाधते। हस्तयोः पादयोः च सन्धिषु वेदना। श्रान्तिः तावद्भवति यत् किञ्चित् सञ्चारः कृतः चेदपि अहं श्रान्तः भवामि। श्रान्तिकारणतः प्राणाः गच्छेयुः वा इत्यपि भीतिः भवति इति। वैद्यः तस्य नाडीपरीक्षां कृत्वा अवदत्, आगमने विलम्बः कृतः भवता। रोगः प्रवृद्धः दृश्यते। प्राणघातकः असुरमेहः अयम्। तथापि अलं चिन्तया। मासं यावत् मया दत्तम् औषधं सेवितं चेत् भवान् पूर्णतः स्वस्थः भविष्यति इति। वैद्येन यत् औषधं सकृत् दत्तं तस्य सेवनात् एव राक्षसः उत्साहं प्राप्तवान् इव। सः कृतज्ञतापूर्वकम् अवदत्, श्वः एतस्मिन् एव समये आगमिष्यामि इति। राक्षसस्य निर्गमनस्य अनन्तरं कोपेन द्वारं पिधाय पतिं निन्दन्ती भानुमती उक्तवती, मानवेभ्यः तु भवता शुल्कं न स्वीक्रियते। राक्षसात् वा कुतः शुल्कं न स्वीकरणीयम्? राक्षसस्य उपकारतः को वा लाभः भवतः? स तु मानवानां शत्रुः इति। तदा रघुनन्दनः शान्तेन एव स्वरेण, भोः, अहं मम वृत्तिं वाणिज्यीकर्तुं न इच्छामि। यद्यपि मया औषधं दीयते, तथापि स्वास्थ्यलाभः तु भगवतः अनुग्रहेण भवति। स्वास्थ्यं प्राप्तवन्तः यत् अर्पयन्ति ततः तृप्तिः प्राप्तव्या अस्माभिः। अत्याशा न श्रेयसे। औषधस्वीकर्ता कः इति परीक्ष्य अहम् औषधं न ददामि। औषधानमात्रं मम कर्तव्यं, तत् अहं श्रद्धया पालयामि इति। अत्युः उपदेशः भानुमत्याः प्रियः नाजातः।
सा निश्चितवती यत् श्वः राक्षसः यदा आगमिष्यति तदा शुल्कविषयप्रस्तावम् अवश्यं करिष्यामि इति। अनन्तरदिने राक्षसः औषधं सेवित्वा यदा निर्गन्तुम् उद्युक्तः तदा भानुमती उक्तवती, राक्षसार्य, भवतः चिकित्सार्थम् एतावता एव मम आर्यपुत्रेण 100 रूप्यकाणि व्ययितानि। अतः श्वः अपि भवान् रिक्तहस्तः सन् मा आगच्छतु कृपया इति। एतत् श्रुत्वा राक्षसः नितरां कुपितः। किं मत्तः धनम् अपेक्ष्यते भवति? कियद्धार्ष्ट्रियं भवत्याः! धनव्यामोहवतां विषये महान् कोपः मम। अतः अहम् अरण्ये धनवतः जनान् एव गृहीत्वा धनं वशीकृत्य खादिष्यामि इति कोपेन अवदत् सः। राक्षसस्य वचनस्य श्रवणात् भानुमती नितरां भीता। अतः सा मौनम् आश्रितवती। किन्तु एतस्मात् सम्भाषणात् तया ज्ञातं यत् राक्षसस्य आवासस्थाने प्रभूतम् ऐश्वर्यम् अस्ति इति। तस्य वासस्थानं ज्ञायेत चेत् मया प्रभूतानि आभरणानि प्राप्येरन् इति चिन्तयित्वा सा राक्षसस्य वासस्थानस्य अन्वेषणार्थम् एकम् उपायं कृतवती। एकदा सायंकाले सा अहं मातृगृहं गच्छामि इति पतिम् उक्त्वा गृहं निर्गतवती। ततः ग्रामात् बहिः गुल्मानां पृष्ठतः स्थितवती। मध्यरात्रे राक्षसः वैद्यं दृष्ट्वा यदा प्रतिप्रस्थितवान् तदा सा तं रहसि अनुसृतवती। एतेन तया राक्षसस्य गुहा ज्ञाता। रात्रौ गुहासमीपे एव स्थितवती सा। अनन्तरदिने राक्षसस्य निर्गमनपर्यन्तम् अपि सा तत्रैव स्थितवती। धनपिशाचग्रस्तां तां बुभुक्षा पिपासा निद्रा श्रान्त्यादयः न अबाधन्त। अनन्तरदिने मध्यरात्रसमये गुहतः राक्षसस्य निर्गमनस्य अनन्तरं सा गुहां प्रविष्टवती। गुहायाः एकस्मिन् कोणे चर्मस्यूतद्वयम् आसीत्। एकस्मिन् आभरणानि, अपरस्मिन् सुवर्णनाणकानि च आसन्। तानि दृष्ट्वा महान्तं सन्तोषं प्राप्तवती सा। तत् स्यूतद्वयम् अपि स्कन्धे आरोप्य अन्यमार्गेण प्रस्थाय उषःकालसमये सा गृहं प्राप्तवती। तत्समये रघुनन्दनः स्नानगृहे आसीत्। एषा विना शब्दं प्रविश्य गृहस्य पृष्ठभागे तत् स्यूतद्वयं स्थापितवती। अतः रघुनन्दनः तया कृतं किमपि न ज्ञातवान् एव। अल्पे एव काले तया पादयोः समग्रे शरीरे च महती वेदना प्राप्ता। श्रान्तिकारणतः, आहाराभावतः, स्यूतवहनतः च एवं जातं स्यात् इति चिन्तितवती सा शय्यां सुप्तवती। क्रमेण तस्याः वेदना प्रवृद्धा। वेदनासूचकः ध्वनिः तस्याः मुखतः निरन्तरं निर्गतः। तं ध्वनिं श्रुत्वा रघुनन्दनः पत्न्याः समीपम् आगतवान्। तां परीक्ष्य कश्चन गुलिकाः तस्यै दत्तवान् सः। तस्मिन् दिने मध्यरात्रसमये राक्षसः महता उत्साहेन रघुनन्दनसमीपम् आगतवान्। सः आनन्देन, वैद्यमहाशय, भवतः औषधं रामबाणायते। अद्य अहं पूर्णरूपेण स्वस्थः भवामि। अहं भवते उपायनरूपेण सुवर्णनाणकानि, स्वर्णाभरणानि च दातुम् इच्छामि स्म। किन्तु दौर्भाग्यवशात् केनचित् तानि लुण्ठितानि। एतस्मात् स्पष्टं यत् मम वासस्थानं केनचित् ज्ञातम् इति। अतः अहम् अन्यत्र गच्छन् अस्मि। भवता मम महान् उपकारः कृतः। धनदाने असमर्थः अपि अहम् अग्रे केनचित् रूपेण भवतः साहाय्यं करिष्यामि एव इति उक्त्वा ततः निर्गतवान्। राक्षसस्य गमनानन्तरं भानुमत्याः वेदना इतोपि प्रवृद्धा। सा रुदती उक्तवती, मम हस्तौ पादौ च शक्तिहीनौ, महती पिपासा, सर्वेषु सन्धिषु वेदना, नेत्रे च तपतः, कृपया किञ्चित् औषधं ददातु इति। रघुनन्दनः धावन् पत्न्याः प्रकोष्ठं गत्वा नाडीं परीक्ष्य आश्चर्येण अवदत्,
राक्षसे यः रोगः आसीत् तस्यैव लक्षणानि भवत्यां दृश्यन्ते। कथमेतत् इति तु न ज्ञायते इति। पत्युः वचनं श्रुतवत्याः भानुमत्याः मुखं विवर्णनं जातम्। सा रुदती एव आत्मना कृतं सर्वं पतिं निवेद्य क्षमां प्रार्थयन्ती उक्तवती, राक्षसस्य पापभूयिष्ठं धनं शुष्ककूपे क्षिपतु तावत्। तत् यावत् गृहे भवति तावत् अहं स्वस्था न भविष्यामि इति। तदा रघुनन्दनः अवदत्, धनं सदा परिशुद्धम् एव। उपयोक्तुः उद्देश्यम् अवलम्ब्य तस्मिन् सदसद्भेदः। कूपे धनस्य क्षेपणम् अपि दोषाय। तद्धनं वयं तु न इच्छामः। अतः तत् ग्रामाधिकारिणे यच्छाम। सः ग्रामजनानां कल्याणाय तस्य उपयोगं करोतु नाम। ततः वयम् अपि अल्पं पुण्यं प्राप्नुयाम इति। भानुमती सहमतिं दर्शयन्ती अवदत्, भवतः कथनं युक्तम्। लोककल्याणात् अस्माकम् अपि हितम्। मयि तु धनपिशाचः प्रविष्टः आसीत्, अतः दुर्बुद्धिः उत्पन्ना। इदानीं तु मया विवेकः प्राप्तः अस्ति, धिक् पतनहेतुकम् इति। राक्षसाय यत् औषधं दत्तं तस्य अल्पः भागः भवत्या सेव्यते चेदपि भवती स्वस्था भविष्यति। अतः अलं चिन्तय इति वदन् पत्न्यै औषधं दत्तवान् रघुनन्दनः। कथा समाप्ता।